आपातालनभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालाः सुललितवपुषः शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। व्यास उवाच प्रजापतीनां प्रथमं तेजसां पुरुषं प्रभुं भुवनं भूर्भुवं देवं सर्वलोकेश्वरं प्रभुम् ईशानां वरदं पार्थ दृष्टवानसि शङ्करं तं गच्छ शरणं देवं वरदं भुवनेश्वरं महादेवं महात्मानमीशानं जटिलं शिवं त्र्यक्षं महाभुजं रुद्रं शिखिनं क्षीरवासनं महादेवं हरं स्थाणुं वरदं भुवनेश्वरं जगत्प्राधानमधिकं जगत्प्रीतमधीश्वरं जगद्योनिं जगद्दीपं जयनं जगतो गतिं विश्वात्मानं विश्वसृजं विश्वमूर्तिं यशस्विनं विश्वेश्वरं विश्ववरं कर्मणामीश्वरं प्रभुं शम्भुं स्वयंभुं भूतेशं भूतभव्यभवोद्भवम् योगं योगेश्वरं सर्वं सर्वलोकेश्वरेश्वरं सर्वश्रेष्ठं जगत्श्रेष्ठं वरिष्ठं परमेष्टिनं लोकत्रयविधातारमेकं लोकत्रयाश्रयं सुदुर्जयं जगन्नाथं जन्ममृत्युजरातिगं ज्ञानात्मानां ज्ञानगम्यं ज्ञानश्रेष्ठं सुदर्विदं दातारं चैव भक्तानां प्रसादविहितान् वरान् तस्य पारिषदा दिव्या रूपैर्नानाविधैर्विभोः वामना जटिला मुण्डा ह्रस्वग्रीवमहोदराः महाकाया महोत्साहा महाकर्णास्तदा परे अनरैर्विकृतैः पादैः पार्थवेषैश्च वैकृतैः ईदृशैस्य महादेवः पूज्यमानो महेश्वरः सशिवस्तात तेजस्वी प्रसादाद्यातिथेऽग्रतः तस्मिन् घोरे सदा पार्थ सङ्ग्रामे रोमहर्षणे द्रौणिकर्णकृपैर्गुप्तां महेश्वासैः प्रहारिभिः कस्तां सेनां तदा पार्थ मनसापि प्रदर्शयेत् ऋते देवान् महेश्वासात् बहुरूपान् महेश्वरात् तातुमुत्सहते कश्चिन्न तस्मिन्नग्रतस्थिते न हि भूतं समन्तेन त्रिषु लोकेषु विद्यते गन्धेनापि हि सङ्ग्रामे तस्य क्रुद्धस्य शत्रवः विसङ्ना हतभूयिष्ठा वेपन्ति च पतन्ति च तस्मै नमस्तु कुर्वन्तो देवास्तिष्ठन्ति वै दिवि ये चान्ये मानवा लोके ये च स्वर्गजितो नराः ये भक्ता वरदं देवं शिवं रुद्रमुमापतिम् इह लोके सुखं प्राप्यते यान्ति परमां गतिम् नमस्कुरुष्व कौन्तेय तस्मै शान्ताय वै सदा रुद्राय सितिकण्ठाय कनिष्ठाय सुवर्चसे कपर्दिने करलाय हर्यक्षवरदाय च याम्याय रक्तकेशाय सद्वृत्ते शङ्कराय च काम्याय हरिनेत्राय स्थाणुवे पुरुषाय च हरिकेशाय मुण्डाय कनिष्ठाय सुवर्चसे भास्कराय सुतीर्थाय देवदेवाय रंहसे बहुरूपाय प्रियाय प्रियवाससे उष्णीषिणे सुवक्त्राय सहस्राक्षाय मीडुषे गिरीशीय सुशान्ताय पतये चिरवाससे हिरण्यबाहवे राजन्नुग्राय पतये दिशां पर्जन्यपतये चैव भूतानां पतये नमः वृक्षाणां पतये चैव गवाञ्च पतये तथा वृक्षैरावृत्तकायाय सेनान्ये मध्यमाय च श्रुवहस्ताय देवाय धन्विने भार्गवाय च बहुरूपाय विश्वस्य पतये मुञ्जवाससे सहस्रशिरसे चैव सहस्रनयनाय च सहस्रबाहवे चैव सहस्रचरणाय च
शरणं गच्छ कौन्तेय वरदं भुवनेश्वरम् उमापतिं विरूपाक्षं दक्षयज्ञनिबर्हणम् प्रजानां पतिमव्यग्रं भूतानां पतिमव्ययम् कपर्दिनं वृषावर्तं वृषनाभं वृषध्वजं वृषदर्पं वृषपतिं वृषशृङ्गं वृषर्षभं वृषाकं वृषभोदारं वृषभं वृषभेक्षणां वृषायुधं वृषशरं वृषभूतं महेश्वरं महोदरं महाकायं द्वीपचर्मनिवासिनं लोकेशं वरदं मुण्डं ब्राह्मण्यं ब्राह्मणप्रियं त्रिशूलपाणिं वरदं खड्गचर्मधरं शुभं पिनाकिनं खड्गधरं लोकानां पतिमीश्वरं प्रपद्ये शरणं देवं शरण्यं चीरवासनम् नमस्तस्मै सुरेशाय यस्य वैश्रवणः सखा सुवाससे नमो नित्यं सुव्रताय सुधन्विने धनुर्धराय देवाय प्रियधन्वाय धन्विने धन्वन्तराय धनुषे धन्वाचार्याय ते नमः उग्रायुधाय देवाय नमः सुरवराय च नमोऽस्तु बहुरूपाय नमस्ते बहुधन्विने नमोऽस्तु स्थाणवे नित्यं नमस्तस्मै सुधन्विने नमोऽस्तु त्रिपुरघ्नाय भवघ्नाय च वै नमः वनस्पतीनां पतये नराणां पतये नमः मातॄणां पतये चैव गणानां पतये नमः गवाञ्च पतये नित्यं यज्ञानां पतये नमः अपां च पतये नित्यं देवानां पतये नमः पूष्णोदन्तविनाशाय त्रक्षाय वरदाय च हराय नीलकण्ठाय स्वर्णकेशाय वै नमः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु ॐ शान्तिः शान्तिः शान्तिः।